ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव। हुतोत ईशभे नमः। नमस्ते अस्तु धन्वने बाहभ्यामुत ते नमः। यात इषु शिवतमा शिवं बभूव ते धनुः। शिवा सर्व्याया तव तया नो रुद्रमृडय। या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्थनुभाषन्तमया गिरिशन्ताभिचाकशीः। यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहिगुंसे पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्च वदामसि यथा नः सर्वमिज्जगत यक्ष्मगुं सुमना असत्। अद्य वोचदधि भक्ता प्रथमो दैव्याभिषक्। अहेगञ्च सर्वान् जम्पयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो आरुणहुत भभ्रुस्सु मङ्गलः। ये चेमागं रुद्र अभितो धिक्षुश्रुता सहस्रसो वैशाखं हेडयीमहे। असव्यावसर्पधि नीलग्रीवो विलोहितः। उत्थैनं गोपा अदृशन् अदृशन्नुदहार्यः। उत्थैनं विश्वा भूतानि सदृष्टा मृडयातिनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे। अतो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः। प्रमुञ्चदन्वनस्त्वमुभयोरात् निर्योज्याम्। याश्च ते हस्तैषभः पराता भगवो वप। अवतत्यदनुस्त्वगुं सहस्राक्षसतेषु दे। निशीर्यशल्यानामुका शिवो न सुमना भव। विज्यन्दनः कपर्धिनो विशल्यो बाणभागं मुत। अनेशन्नस्येषव आपुरस्य निषङ्गतिः। या ते हेतिर्मेरुष्ठमहस्ते बभूव ते धनुः। तय्यास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधायानातताय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो यै सुदस्थभारे अस्मन्निदेहितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव। हुतोत ईशभे नमः। नमस्ते अस्तु धन्वने बाहभ्यामुत ते नमः। यात इषु शिवतमा शिवं बभूव ते धनुः। शिवा सर्व्याया तव तया नो रुद्रमृडय। या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्थनुभाषन्तमया गिरिशन्ताभिचाकशीः। यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहिगुंसे।